जलं समर्पयामि। श्री सरस्वत्यै नमः, वाग्देवतायै नमो नमः। पाद्योः हस्तोः मुखे सुवाचमनीयं जलं समर्पयामि। श्री सरस्वत्यै नमो नमः। वीणापाण्यै नमः, वाग्देवताभ्यै नमो नमः। अब दूसरा से स्नान कीजिए। ओम गंगा यमुना शिव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु। स्नानार्थे जलं समर्पयामि। श्री सरस्वत्यै नमो नमः। पंचामृत। ॐ पञ्चनद्यः सरस्वतीमभियन्ति सस्रोतसः, नहीं, सस्रोतसः सरस्वती तु पञ्चधा सोदेशे भवत्सरित। पंचामृत स्नानं समर्पयामि। श्री सरस्वत्यै नमः, वाग्वादिन्यै नमः, वीणापाणिन्यै नमः। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानं ते शुद्ध जल स्नानं।